चतुःपञ्चाशः सर्गः लङ्कादहनम्। वीक्षमाणस्ततो लङ्काम् कपिकृतमनोरथः वर्धमानसमुत्साह कार्यशेषमचिन्तयत्। किं नु कल्ववशिष्टं मे कर्तव्यमिह साम्प्रतम्। यदेषां रक्षसां भूयः सन्तापजननं भवेत्। वनं तावत् प्रमथितं प्रकृष्टा राक्षसा हताः। बलैकदेशः क्षपितः शेषं दुर्गविनाशनम्। दुर्गे विनाशिते कर्म भवेत् सुखपरिश्रमम्। अल्पयत्नेन कार्येऽस्मिन् मम स्यात् सफलः श्रमः। यो ह्ययं मम लाङ्गूले दीप्यते हव्यवाहनः। अस्य सन्तर्पणं न्याय्यं कर्तुमेभिर्गृहोत्तमैः। तदा प्रदीप्तलाङ्गूलः स विद्युद् इव तोयदः। भवनाग्रेषु लङ्काया विचचार महाकविः। गृहात् गृहं राक्षसानाम् उद्यानानि च वानरः। वीक्षमाणो ह्यसन्त्रस्तः प्रासादांश्च चचारसः। हनुमता वेगवता वानरेण महात्मना लङ्कापुरं प्रदग्धं तद्रुद्रेण त्रिपुरं यथा। अवप्लुत्य महावेगः प्रहस्तस्य निवेशनम्। अग्निं तत्र सनिक्षिप्य श्वसनेन समो बलि। ततोऽन्यत्र पुप्लुवे वेश्ममहापार्श्वस्य वीर्यवान्। उमोच हनुमान् अग्निं कालानल शिखोपमम्। वज्रदंश्रस्य च तथा पुप्लुवे स महाकविः। शुकस्य च महातेजाः सारणस्य च धीमतः। तदा चेन्द्रजितो वेश्म ददाह हरियूतपः। चम्बुमाले सुमालेश्च ददाह भवनं ततः। रश्मिकेतोश्च भवनं सूर्यशत्रोस्तथैव वा। ह्रस्वकर्णस्य दंश्रस्य रामेशस्य च रक्षसः। युद्धोन्मत्तस्य मत्तस्य ध्वजग्रीवस्य रक्षसः। विद्युज्जिह्वस्य घोरस्य तथा हस्तिमुखस्य च। करालस्य विशालस्य शोणिताक्षस्य चैव हि। कुम्भकर्णस्य भवनं मकराक्षस्य चैव हि। यज्ञशत्रोश्च भवनं ब्रह्मशत्रोस्तथैव च। नरान्तकस्य कुम्भस्य निकुम्भस्य दुरात्मनः। वर्जयित्वा महातेजा विभीषणगृहं प्रति। क्रममाणक्रमेणैव ददाह हरिपुङ्गवः। तेषु तेषु महार्हेषु भवनेषु महायशाः। गृहेषु वृद्धिमतां वृद्धिं ददाह स महाकविः। सर्वेषां समतिक्रम्य राक्षसेन्द्रस्य वीर्यवान्। आससादात लक्ष्मीवान् रावणस्य निवेशनम्। ततस्तस्मिन् गृहे मुख्ये नानारत्नविभूषिते। मेरुमन्दरसङ्काशे सर्वमङ्गलशोभिते। प्रदीप्तमग्निमुत्सृज्य लाङ्गूलाग्रे प्रतिष्ठितम्। ननाद हनुमान् वीरो युगान्ते जलदो यथा। श्वसनेन च संयोगादतिवेगो महाबलः। कालाग्निरिव जज्वाल प्रावर्धत हुताशनः। प्रदीप्तमग्निं पवनस्तेषु वेश्मस्वचारयत्। अभूच्छ्वसन संयोगादतिवेगो हुताशनः। तानि काञ्चनजालानि मुक्तामणिमयानि च। भवनानि व्यशीर्यन्त रत्नवन्ति महान्ति च। तानि भग्नविमानानि निपेतुर्धरणीतले। भवनानीव सिद्धानाम् अम्बरात् पुण्यसंक्षये। सञ्जज्ञे तुमुलशब्दो राक्षसानां प्रधावताम्। स्वे स्वे गृहपरित्राणे भग्नोत्साहोर्जितश्रियाम्। नूनमेषोऽग्निरायातः कपिरूपेण हा इति। क्रन्दत्यः सहसा पेतुः स्तनन्धयधरस्त्रियः। काचिदग्निपरीताङ्ग्यो हर्म्येभ्यो मुक्तमोदजाः। वदन्त्यो रेजिरे अभ्रेभ्यः सौदामिन्यैवाम्बरात्। वज्रविद्रुमवैडूर्य मुक्ता रजत संहितान्। विचित्रान् भवनान् धातून् स्यन्दमानां ददर्शसः। नाग्निस्तृप्यति काष्ठानां तृणानां च यथा तथा। हनुमान् राक्षसेन्द्राणां वदे किञ्चिन्न तृप्यति। न हनूमद्विषस्तानां राक्षसानां वसुन्धरा। क्वचित् किं शुकसङ्काशा क्वचिच्छालमलिसन्निभाः। क्वचित् कुङ्कुमसङ्काशा
शिखावग्नेश्च काशिरे हनुमता वेगवता वानरेण महात्मना लङ्कापुरं प्रदग्धं तद्रुद्रेण त्रिपुरं यथा ततस्तु लङ्कापुर पर्वताग्रे समुत्थितो भीमपराक्रमो अग्निः प्रसार्य चूडावलयं प्रदीप्तो हनुमता वेगवता विसृष्टः युगान्तकालानलतुल्यवेगः समारुतोऽग्निर्ववृधे दिविस्तृक् विदूमरश्मिर्भवनेषु सक्तो रक्ष शरीराज्य समर्पितार्चिः आदित्यकोटिसदृशः सुतेजालङ्कां समस्तां परिवार्य तिष्ठन् शब्दरणेकैरश्शनिप्ररूढैर्भिन्दन्निवाण्डं प्रबभौ महाग्निः तत्राम्बरादग्निरतिप्रवृद्धो वृक्षप्रभः किंशुक पुष्पचूडः निर्वाणधूमाकुलराजयश्च नीलोत्पलाभाः प्रचकाशिरेभ्राः वज्री महेन्द्रस्त्रिदशेश्वरो वा साक्षाद्यमो वा वरुणोऽनिलो वा रुद्रोऽग्निरर्को धनदश्च सोमो न वानरोऽयं स्वयमेव कालः किं ब्रह्मणः सर्वपितामहस्य सर्वस्य धातुश्चतुराननस्य विहागतो वानररूपधारी रक्षोपसंहारकरप्रकोपः किं वैष्णवं वा कविरूपमेत्य रक्षो विनाशाय परं सुतेजः अनन्तमव्यक्तमचिन्त्यमेकं स्वमायया साम्प्रतमागतं वा इत्येवमूचुः बहवो विशिष्टा रक्षो गणास्तत्र समेत्य सर्वे सप्राणिसङ्घां समृहां सवृक्षां दग्धां पुरीं तां सहसा समीक्ष ततस्तु लङ्का सहसा प्रदग्धा स राक्षसा साश्वरता सनागा सपक्षिसङ्घा समृगा सवृक्षा रुरोददीना तुमुलं सशब्दम् हातातः पुत्रककान्तमित्र हा जीवितं भोगयुतं सुपुण्यं रक्षोभिरेवं बहुधा ब्रुवद्भिः शब्दकृतो घोरतरस्तु भीमः उदाशनज्वालसमावृता सा अतः प्रवीरा परिवृत्तयोधा हनुमतक्रोधबलाभिभूता बभूव शापो हतेव लङ्का स सम्भ्रमत्रस्त विषण्ण राक्षसां समुज्ज्वलज्वालहुताशनाङ्कितां ददर्श लङ्कां हनुमान् महामनाः स्वयंभुकोपोपहतामिवावनिं भङ्क्त्वा वनं पादपरत्नसङ्कुलं हत्वा तु रक्षांसि महान्ति संयुगे दग्ध्वा पुरीं तां गृहरत्नमालिनीं तस्थौ हनुमान् पवनात्मजः कविः त्रिकूटशृङ्गाग्रतले विचित्रे प्रतिष्ठितो वानर राजसिंहः प्रदीप्तलाङ्गूलकृताचिमालि यराजतादित्य इवांशुमालि स राक्षसांस्तान् सुबहुंश्च हत्वा वनं च भङ्क्त्वा बहुपादपं तत् विसृज्य रक्षो भवनेषु चाग्निं जगाम रामं मनसा महात्मा ततस्तु तं वानरवीरमुख्यं महाबलं मारुततुल्यवेगं महामतिं वायुसुतं वरिष्ठं प्रतुष्टुवुर्देवगणाश्च सर्वे भङ्क्त्वा वनं महातेजा हत्वा रक्षांसि संयुगे दग्ध्वा लङ्कापुरीं रम्यां राजस महाकविः लङ्कां समस्तां सन्दीप्य लाङ्गूलाग्निं महाबलः निर्वापयामास सदा समुद्रे हरिसत्तमः तत्र देवास गन्धर्वा सिद्धाश्च परमर्षयः दृष्ट्वा लङ्का प्रदग्धां तां विस्मयं परमं गताः तं दृष्ट्वा वानरश्रेष्ठं हनुमन्तं महाकविं कालाग्निरिति सञ्चिन्त्य सर्वभूतानि तत्र सुः देवाश्च सर्वे मुनिपुङ्गवाश्च गन्धर्वविद्याधरपन्नगाश्च भूतानि सर्वाणि महान्ति तत्र जग्मुः परां प्रीतिमतुल्यरूपाम् इति श्रीमद् रामायणे सुन्दरकाण्डे 54 सर्गः।